्रीं श्रीं क्रीं श्रीं कुबेराय अष्टनक्ष्मी ॐ ह्रीं श्रीं क्रीं श्रीं मम गहदनं पुरय पुरय नमः अष्टलक्ष्मी मम गृहधनम् पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम पुरय पुरय नमः पुरय पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहदनम् ॐ ह्रीं श्रीं श्रीं कुबेराय अष्टनक्ष्मि मम ग्रहदनम् पुरयपूरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टनक्ष्मि मम नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहदनम् पुरयपूरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम पुरय पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम पुरय पुरय नमः पुरय नमः ॐ श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मि मम नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम गृहधनम् पुरयपूरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहधनम् पुरयपूरय नमः अष्टलक्ष्मी मम पुरय पुरय नमः ॐ ह्रीं श्रीं क्लीं श्रीं कुबेराय अष्टलक्ष्मी मम पुरय पुरय नमः ॐ ह्रीं श्रीं क्लीं श्रीं कुबेराय अष्टलक्ष्मी मम पुरय पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम पुरय पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम गृहधनम् पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम पुरय पुरय नमः ॐ ह्रीं श्रीं क्लीं श्रीं कुबेराय अष्टलक्ष्मि मम नमः ॐ ह्रीं श्रीं क्लीं श्रीं कुबेराय अष्टलक्ष्मी मम पुरय पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टनक्ष्मि मम पुरय पुरय नमः ॐ ह्रीं श्रीं ह्रीं श्रीं कुबेराय अष्टलक्ष्मि मम ग्रहदनम् ॐ ह्रीं श्रीं क्रीं कुबेराय अष्टलक्ष्मी मम गृहधनम् पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम पुरय पुरय नमः अष्टलक्ष्मी मम गृहधनम् पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम पुरय पुरय नमः अष्टलक्ष्मी मम गृहधनम् पुरय पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम गृहधनम् पुरय पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम गृहधनम् पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम पुरय पुरय नमः

अष्टलक्ष्मी मम नमः ॐ ह्रीं श्रीं भीं श्रीं कुबेराय अष्टलक्ष्मी मम नमः ॐ ह्रीं श्रीं भीं श्रीं कुबेराय अष्टलक्ष्मी मम पुरय पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम पुरय पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम पुरय पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम पुरय पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम गृहधनम् पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मि मम पुरय पुरय नमः मम ग्रहदनम् ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहदनम् ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहधनम् पुरयपूरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहधनम् पुरयपूरय नमः मम पुरय पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहधनम् ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम गृहधनम् पुरयपूरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहधनम् पुरयपूरय नमः अष्टलक्ष्मी मम गहधनम् पुरयपूरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम गहधनम् पुरयपूरय नमः अष्टलक्ष्मी मम पुरय पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम पुरय पुरय नमः अष्टलक्ष्मी मम गृहधनम् पुरयपूरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहधनम् पुरयपूरय नमः अष्टनक्ष्मि मम गृहधनम् पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टनक्ष्मि मम पुरय पुरय नमः अष्टलक्ष्मी मम पुरय पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम पुरय पुरय नमः अष्टलक्ष्मी मम पुरय पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम पुरय पुरय नमः ॐ ह्रीं श्रीं भीम् अष्टलक्ष्मी मम पुरय पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम पुरय पुरय नमः अष्टलक्ष्मी मम पुरय पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम पुरय पुरय नमः अष्टलक्ष्मी मम पुरय पुरय नमः ॐ ह्रीं श्रीं भीं श्रीं कुबेराय अष्टलक्ष्मी मम पुरय पुरय नमः ॐ ह्रीं श्रीं भीं श्रीं कुबेराय अष्टलक्ष्मी मम गहधनम् पुरयपूरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम गहधनं पुरयपूरय नमः ष्टनक्ष्मि मम ग्रहदनं ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टनक्ष्मि मम ग्रहदनम् ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम गृहधनम् पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम पुरय पुरय नमः अष्टलक्ष्मी मम गृहधनम् पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम पुरय पुरय नमः

अष्टलक्ष्मी मम पुरय पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम पुरय पुरय नमः अष्टलक्ष्मि मम गृहधनम् पुरयपूरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मि मम ग्रहधनम् पुरयपूरय नमः अष्टलक्ष्मी मम गृहधनम् पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम पुरय पुरय नमः अष्टलक्ष्मी मम पुरय पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम पुरय पुरय नमः अष्टलक्ष्मी मम गृहधनम् पुरयपूरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहधनम् पुरयपूरय नमः अष्टलक्ष्मी मम गृहधनम् पुरयपूरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहधनं पुरयपूरय नमः अष्टनक्ष्मि मम ग्रहधनम् पुरयपूरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टनक्ष्मि मम ग्रहधनम् पुरयपूरय नमः अष्टलक्ष्मी मम गृहधनम् पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम पुरय पुरय नमः ूरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टनक्ष्मि मम ग्रहधनं पुरयपूरय नमः अष्टलक्ष्मी मम ग्रहधनम् पुरयपूरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम ग्रहधनम् पुरयपूरय नमः अष्टलक्ष्मी मम ग्रहदनम् पुरयपूरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मि मम ग्रहदनम् पुरयपूरय नमः अष्टलक्ष्मी मम गृहधनम् पुरय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम पुरय पुरय नमः अष्ट मम गृहधनम् पुरय पुरय नमः